भूमादिरेगमभिवीक्ष्य तदाघमोक्षे ब्रह्मा परीक्षितुमना सपरोक्षभावं निन्येध वत्सगणान् प्रविदत्य माया वत्सानवीक्ष्य विवशे पशुपोत्करे दुकाम इव धामदानुवर्ती त्वं सा मि भुक्तकमलो गतवांस्तदानीं भोक्तां स्तिरोधित सरोजभवकुमारान् वत्सायितस्तदनु गोपगणायितस्त्वं शीक्यादिभाण्डमुरलीगवलादिरूपः प्राग्वद्विहृत्य विपिनेषु चिराय सायं त्वं माययाध बहुधा व्रजमाययाध त्वामेव शिक्यगवलादिमयं दधानो भूयस्त्वमेव पशुवत्सगबालरूपः गोरूपिणीभिरपि गोपवधूमयीभिरासादितोऽसि जननीभिरदि प्रहर्षात् जीवं हि कञ्चिदभिमानवशास्त्वकीयं मत्वा तनुज इति रागभरं वहन्त्यः आत्मनमेव तु भवन्दमवाप्यसूनं प्रीतिं ययुर्न कियतीं वनिदाश्च गावः एवं प्रतिक्षण विजृम्भितहर्षभारनिःशेषगोपगणलालितभूरिमूर्तिं त्वामग्रजोऽपि बुबुधे किल वत्सरान्दे ब्रह्मात्मनोरपि महान् युवयोर्विशेषः वर्षावधौ नवपुरादनवत्सपालान् दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे प्रादीदृश प्रतिनवान् भूषांश्च दुर्भुजयुज सजलाम्बुदाभान् प्रत्येकमेव कमलापरिलाङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानि मीलितदृशः सनगादियोगीव्यासेवितान् कमलभोर्भवतो ददर्श नारायणाकृतिमसङ्ख्यतमां निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष्य धाता मायानिमग्नहृदयो विमुमोहयावदेको यावदेको बभूविध तदा नश्यन्मदे तदनु विश्वपदिं मुहुस्त्वां नत्वा च नूतवति धातरि धामया ते पोतैः समं प्रमुदितैः प्रविशन्निकेतं वालयाधिप विभो रोगात्